सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। नवमस्य दशकस्य नवमः श्लोकः। शतं कृततपास्ततः स खलु दिव्यसंवत्सरान् अवाप्य च तपोबलं अतिबलं च पूर्वाधिकम् उदीक्ष्य किल कंपितं पयसि पंकजं वायुना भवद्बलविजृम्भितः पवनपाथसी पीतवान्। पदच्छेदः। शतं कृततपाः ततः सः खलु दिव्यसंवत्सरान् अवाप्य च तपोबलं मतिबलं च पूर्वाधिकम् उदीक्ष्य किल कंपितं पयसि पंकजं वायुना भवद्बलविजृम्भितः पवनपाथसी पीतवान्। अन्वयः। ततः सः खलु शतं दिव्यसंवत्सरान् कृततपाः पूर्वाधिक तपोबलं मतिबलं च अवाप्य च पंकजं पयसि वायुना कंपितं किल उदीक्ष्य भवद्बलविजृम्भितः पवनपाथसी पीतवान्। अक्षतां भुवनत्रयी रचनदक्षतां लभस्व भक्तिः अत्युत्कटा भवतु इत्येवं ब्रह्माणम् अनुगृह्य भगवति तिरोहिते सति ब्रह्मणः प्रवृत्तिम् आह। अनुग्रहप्राप्त्यनन्तरं ब्रह्मा किं कृतवान् इति वदति। ततः वरलाभानन्तरं भगवदनुग्रहानन्तरं कुरु तपश्च भूयो विधे इति भगवदाज्ञां शिरसि निधाय सः ब्रह्मा खलु शतं दिव्यसंवत्सरान् शतं दिव्यान् संवत्सरान् कालाध्वनोरत्यन्तसंयोगे इति द्वितीया विभक्तिः। कृततपाः कृतं तपः येन सः तपः आचरन् पूर्वाधिकं तपोबलं मतिबलं च अवाप्य च सः ब्रह्मा पूर्वाधिकं पूर्वस्मात् अधिकं तपोबलं तपसां बलम् अतएव मतिबलं च बुद्धिसामर्थ्यं च विज्ञानबलं मनःशक्तिं च अवाप्य प्राप्य अग्रे किं कृतवान् पंकजं पयसि वायुना कंपितं किल उदीक्ष्य पवनपाथसी पीतवान्। पंकजं पंके अथवा पंकात् वा जायते इति पंकजं स्वाधिष्ठानभूतं कमलं विधिः यस्मिन् उपविशति तत् कमलं पयसि वायुना कंपितं पयसि जले पयः जलं पयसि जले एकार्णवे कारण जले वायुना कंपितं पंकजं वायुना कंपितं तात्कालिकेन तत्कालीनेन प्रलयकालीनेन अत्युत्कटेन वातेन कंपितं चलितं किल उदीक्ष्य विलोक्य कमलं वायुना कंपितं दृष्ट्वा तरंगाणां चलनेन पंकजस्य कंपनं भवति। वायुरस्ति चेत् जले तरंगाः जायन्ते। वायुरस्ति जलमस्ति इति ज्ञात्वा उदीक्ष्य पवनपाथसी पीतवान्। पवनश्च पाथश्च पवनपाथसी इति इतरेतरयोग द्वन्द्वात् द्वितीयायां द्विवचने वातश्च जलं च इति पाथः पाथसी पाथांसि सः जलं वायुं च पीतवान् न्यपिबत् किल किल इति पुराणप्रसिद्धिं सूचयति। ननु कथं ब्रह्मणः एकार्णवजलादिपानसामर्थ्यं जातमिति चेत् अत्राह भवद्बलविजृम्भितः भवानेव बलं तेन विजृम्भितः वर्धितः सन् वैकुण्ठः एव बलं
भवद्बलं तेन वर्धितः सन् प्रभावितः सन् पवनपाथसी पीतवान्। भगवद्बलविषये भागवते प्रह्लादचरिते उच्यते। कः तव बलम् इति हिरण्यकशिपुः प्रह्लादं पृच्छति। तदा प्रह्लादवचनमस्ति। श्रीप्रह्लाद उवाच न केवलं मे भवतश्च राजन् स वै बलं बलिनां चापरेषां परावरे अमी स्थिरजङ्गमा ये ब्रह्मादयो येन वशं प्रणीताः। परे अवरे उत्कृष्टे निकृष्टे स्थिरजङ्गमाः चराचराः ब्रह्मादयः ये येन पुरुषेण वशं प्रणीताः एते सर्वे यस् वशे सन्ति स वै मम बलम्। न केवलं मम प्रह्लादस्य भवतः च हिरण्यकशिपोः च अपरेषाम् अन्येषां बलिनां बलवतां च बलं सः एव। समानसन्दर्भः नारायणीये अपि अग्रे 24तमे दशके श्लोकोऽस्ति। पिता शृण्वन् बालप्रकरमखिलं त्वत्स्तुतिपरं रुषान्धः प्राहेणं कुलहतक कस्ते बलमिति। बलं मे वैकुण्ठस्तव च जगतां चापि स बलं स एव त्रैलोक्यं सकलमिति धीरोऽयमगदीत्। बलं मे वैकुण्ठः तव च जगतां चापि स बलम् इति प्रह्लादबालकः उक्तवान्। भवद्बलविजृम्भितः सन् ब्रह्मा पवनपाथसी पीतवान्। भागवते किं वदति ब्रह्मणः प्रवृत्तिविषये इति पश्यामः। मैत्रेय उवाच विरिञ्चोऽपि तथा चक्रे दिव्यं वर्षशतं तपः आत्मन्यात्मानमावेश्य यथाह भगवानजः तद्विलोक्याब्जसम्भूतो वायुना यदधिष्ठितः पद्ममम्भश्च तत्कालकृतवीर्येण कम्पितम् तपसा ह्येधमानेन विद्यया चात्मसंस्थया विवृद्धविज्ञानबलो न्यपात् वायुं सहाम्भसम्। अजः भगवान् नारायणः यद् आह नारायणस्य वचनानुसारं विरिञ्चः अपि ब्रह्मापि आत्मनि परमात्मनि आत्मानं मनः आवेश्य संस्थाप्य दिव्यं वर्षशतं तथा तपः चक्रे तपः कृतवान्। सः अब्ज सम्भूतः ब्रह्मा यत् यस्मिन् अधिष्ठितः तत्पद्मम् अम्भः च तत्कालकृतवीर्येण प्रलयकाल वायुना कम्पितं विलोक्य एधमानेन वर्धमानेन तपसा आत्मसंस्थया विद्यया च विवृद्धविज्ञानबलः सन् अम्भसा सह कारणजलेन सह वायुं न्यपात् पीतवान् इति भागवते। पवनपाथसी पीतवान् इति नारायणीये। भगवतः विष्णोः अनुग्रहानन्तरं तपश्चरणाय भगवतः आज्ञां शिरसि निधाय सः ब्रह्मा 100 दिव्यसंवत्सरान् तपः अनुष्ठाय पूर्वस्मात् अधिकं तपोबलम् अत एव मतिबलं च प्राप्य स्वाधिष्ठानभूतं कमलम् एकार्णवे तात्कालिकेन अत्युत्कटेन वायुना चलितं विलोक्य भवद्बलेन वर्धितः सन् वायुं जलं च पीतवान्। 100 कृततपास्ततः स खलु दिव्यसंवत्सरान् अवाप्य च तपोबलं मतिबलं च पूर्वाधिकम् उदीक्ष्य किल कम्पितं पयसि पङ्कजं वायुना भवद्बलविजृम्भितः पवनपाथसी पीतवान्। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ओम् श्रीगुरुभ्यो नमः। हरिः ओम्। धन्यवादः।